नमस्कार, धार्मिक चॅनलमध्ये सर्वांचं स्वागत आहे. श्री गणेश नामावली. ॐ गुणभुजे नमः। ॐ गुणबन्धनाय नमः। ॐ गुणगद्याय नमः। ॐ गुणरुधाय नमः। ॐ गुणस्थायिने नमः। ॐ गुणदायिने नमः। ॐ गुणोत्कटाय नमः। ॐ गुणचक्रचराय नमः। ॐ गुणवताराय नमः। ॐ गुणबान्धवाय नमः। ॐ गुणबन्धवे नमः। ॐ गुणप्राज्ञाय नमः। ॐ गुणप्राज्ञाय नमः। ॐ गुणाललाय नमः। ॐ गुणधात्रे नमः। ॐ गुणप्राणाय नमः। ॐ गुणगोपाय नमः। ॐ गुणाश्रयाय नमः। ॐ गुणयायिने नमः। ॐ गुणदायिने नमः। ॐ गुणपाय नमः। ॐ गुणपालकाय नमः। ॐ गुणायतनवे नमः। ॐ गौणाय नमः। ॐ गीर्वाणाय नमः। ॐ गुणगौरवाय नमः। ॐ गुणवत्सपूजितपदाय नमः। ॐ गुणवत्सप्रीतिदाय नमः। ॐ गुणवते नमः। ॐ गीतकीर्तये नमः। ॐ गुणवद्यशौर्यदाय नमः। ॐ गुणवद्यवरदाय नमः। ॐ गुणवत्सप्रतिपालकाय नमः। ॐ गुणवन्दुणसन्तुष्टाय नमः। ॐ गुणवद्रचितद्रवाय नमः। ॐ गुणवद्रशणपराय नमः। ॐ गुणवत्प्रणयप्रियाय नमः। ॐ गुणवच्चक्रसञ्चाराय नमः। ॐ गुणत्वकीर्तिवर्धनाय नमः। ॐ गुणवन्दुणस्थाय नमः। ॐ गुणवन्दुणरक्षणाय नमः। ॐ गुणवत्प्रोषकराय नमः। ॐ गुणवच्चुतृसूदनाय नमः। ॐ गुणवत्सिद्धिदात्रे नमः। ॐ गुणवन्द्रोवरप्रदाय नमः। ॐ गुणवत्सप्रवणस्वान्ताय नमः। ॐ गुणवन्दुणभूषणाय नमः। ॐ गुणवत्कुलद्यशी विनाशकरशमाय नमः। ॐ गुणिस्तुतगुणाय नमः। ॐ गर्जतप्रलयाबुधनिस्वनाय नमः। ॐ गजाय नमः। ॐ गजाननाय नमः। ॐ गजपतये नमः। ॐ गर्जानागयुद्धविशारदाय नमः। ॐ गजकर्णाय नमः। ॐ गजराजाय नमः। ॐ गजाननाय नमः। ॐ गजस्वरूपधराय नमः। ॐ गर्जते नमः। ॐ गजयुत्तोधवनये नमः। ॐ गजाधीशाय नमः। ॐ गजाधराय नमः। ॐ गजासुरजयोद्धराय नमः। ॐ गजन्ताय नमः। ॐ गजवराय नमः। ॐ गजकुम्भाय नमः। ॐ गजध्वनये नमः। ॐ गजमायाय नमः। ॐ गजमयाय नमः। ॐ गजश्रिते नमः। ॐ गजगर्जिताय नमः। ॐ गजामहाराय नमः। ॐ गजपुष्टिप्रदायकाय नमः। ॐ गजपुत्रये नमः। ॐ गजदात्रे नमः। ॐ गजहेतवे नमः। ॐ गजाधिपाय नमः। ॐ गजमुखाय नमः। ॐ गजकुलप्रवराय नमः। ॐ गजदैत्यघ्ने नमः। ॐ गजकेतवे नमः। ॐ गजाध्यक्षाय नमः। ॐ गजसेतवे नमः। ॐ गजकृतये नमः। ॐ गजावन्द्याय नमः। ॐ गजप्राणाय नमः। ॐ गजसेव्याय नमः। ॐ गजप्रभवे नमः। ॐ गजमताय नमः। ॐ गजेशानाय नमः। ॐ गजेशाय नमः। ॐ गजपुङ्गवाय नमः। ॐ गजदन्तधराय नमः। ॐ गर्जन्मदुपाय नमः। ॐ गजवेषभृते नमः। ॐ गजश्चतये नमः। ॐ गजाग्रथाय नमः। ॐ गजयायिने नमः। ॐ गजाजयाय नमः। ॐ गजराजे नमः। ॐ गजयुतस्थाय नमः। ॐ गजगञ्जकभञ्जकाय नमः। ॐ गजीर्तोच्चत्यासिने नमः। ॐ गर्जितत्रातविष्टपाय नमः। ॐ गानज्ञानिने नमः। ॐ गानकुशलाय नमः। ॐ गानतत्त्वविवेचकाय नमः। ॐ गानग्लाकिने नमः। ॐ गानरसाय नमः। ॐ गानज्ञानपरायणाय नमः। ॐ गानागमन्याय नमः। ॐ गानागाय नमः। ॐ गानप्रवणचेतनाय नमः। ॐ गानध्येयाय नमः। ॐ गानगम्याय नमः। ॐ गानध्यानपरायणाय नमः। ॐ गानभुवे नमः। ॐ गानकृते नमः। ॐ गानचतुराय नमः। ॐ गानविद्याविशारदाय नमः। ॐ गानशीलाय नमः। ॐ गानशालिने नमः। ॐ गतश्रमाय नमः। ॐ ज्ञानविज्ञानसम्पन्नाय नमः। ॐ गानश्रवणलालसाय नमः। ॐ गानायत्ताय नमः। ॐ गानमयाय नमः। ॐ गानप्रणयवते नमः। ॐ गानधात्रे नमः। ॐ गानबुद्धये नमः। ॐ गानोत्सुकमनसे नमः। ॐ गानोत्सुकाय नमः। ॐ गानभूमये नमः। ॐ गानस्मे नमः। ॐ गुणोज्ज्वलाय नमः। ॐ गानाङ्गज्ञानवते नमः। ॐ गानमानवते नमः। ॐ गानपेशलाय नमः। ॐ गानस्वप्रणयाय नमः। ॐ गानसमुद्राय नमः। ॐ गानभूषणाय नमः। ॐ गानसिन्धवे नमः। ॐ गानपराय नमः। ॐ गानप्राणाय नमः। ॐ गणाश्रयाय नमः। ॐ गानैकभुवे नमः। ॐ गानदृष्टाय नमः। ॐ गानचुष्यसे नमः। ॐ गणैकदृशे नमः। ॐ गानमत्ताय नमः। ॐ गानरुचये नमः। ॐ गानविदे नमः। ॐ गानविप्रिताय नमः। ॐ गानान्तरात्मने नमः। ॐ गानाढ्याय नमः। ॐ गानभ्राजत्स्वभाय नमः। ॐ गानमयाय नमः। ॐ गानधराय नमः। ॐ गानविद्याविशोधराय नमः। ॐ गानाहितज्ञाय नमः। ॐ गानेन्द्राय नमः। ॐ गानलीनाय नमः। ॐ गतिप्रियाय नमः। ॐ गानाधीशाय नमः। ॐ गानलयाय नमः। ॐ गानाधाराय नमः। ॐ गतीश्वराय नमः। ॐ गानवन्मादनाय नमः। ॐ गानबुद्धवे नमः। ॐ गानैकबुद्धिमते नमः। ॐ गानताननताय नमः। ॐ गानतानदानविमोहिताय नमः। ॐ गुरवे नमः। ॐ गुरुधरशरणये नमः। ॐ गुरुतत्त्वार्थदर्शनाय नमः। ॐ गुणस्तुताय नमः। ॐ गुरुगुणाय नमः। ॐ गुरुमायाय नमः। ॐ गुरुप्रियाय नमः। ॐ गुरुकीर्तये नमः। ॐ गुरुपूजाय नमः। ॐ गुरुवक्षसे नमः। ॐ गुरुप्रभाय नमः। ॐ गुरुलक्षणसम्पन्नाय नमः। ॐ गुरुद्रोहपराग्नमुखाय नमः। ॐ गुरुविद्याय नमः। ॐ गुरुप्राणाय नमः। ॐ गुरुबाहबलोच्चयाय नमः। ॐ गुरुदैत्यप्राणहराय नमः। ॐ गुरुदैत्यापहारकाय नमः। ॐ गुरुगर्वहराय नमः। ॐ गृहप्रवराय नमः। ॐ गुरुदर्पघ्ने नमः। ॐ गुरुगौरवदायिने नमः। ॐ गुरुविद्योपहारकाय नमः। ॐ गुरुशुण्डाय नमः। ॐ गुरुस्कन्धाय नमः। ॐ गुरुजङ्घाय नमः। ॐ गुरुप्रथाय नमः। ॐ गुरुभालाय नमः। ॐ गुरुगलाय नमः। ॐ गुरुश्रिये नमः। ॐ गुरुगर्वनुदे नमः। ॐ गुरवे नमः। ॐ गुरुपिन्नसाय नमः। ॐ गुरुप्रणलालसाय नमः। ॐ गुरुमुखाय नमः। ॐ गुरुकुलस्थायिने नमः। ॐ गुणगुरवे नमः। ॐ गुरुसंशयभक्ते नमः। ॐ गुरुमानप्रदायकाय नमः। ॐ गुरुधर्मसदाराध्याय नमः। ॐ गुरुधर्मनिकेतनाय नमः। ॐ गुरुदैत्यगलच्चित्रे नमः। ॐ गुरुसंज्ञाय नमः। ॐ गुरुद्वितये नमः। ॐ गुरुधर्माग्रहण्याय नमः। ॐ गुरुधर्मधुरन्धराय नमः। ॐ गरिष्ठाय नमः। ॐ गुरुसन्तापशमनाय नमः। ॐ गुरुपूजिताय नमः। ॐ गुरुधर्मधराय नमः। ॐ गुरुधर्मधराय नमः। ॐ गदापहाय नमः। ॐ गुरुशास्त्रविचारज्ञाय नमः। ॐ गुरुशास्त्रविचारज्ञाय नमः। ॐ गुरुशास्त्रार्थनिलयाय नमः। ॐ गुरुशास्त्रालयाय नमः। इति श्री गणेश नामावली संपूर्णं। श्री गणेश चरणविन्दार्पणमस्तु।